वां ह्रीं ॐ वागधीश्वरी क्रां ह्रीं ह्रूं कालिका देवी क्षां श्रीं शूं मे शुभम् कुरु हुं हुं हुङ्काररूपिण्यै जं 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 जम्भनादिनी धां भीं ह्रूं भैरवी भद्रे भवान्यै ते नमो नमः अं कं चं तं कं पं जं शं ह्रीं धूं ऐं वीं हं शं धियाग्रम् त्रोटय दीप्तम् कुरु स्वाहा वां ह्रीं ॐ पार्वती पूर्णा खां ह्रीं ॐ खेचरी तथा सां श्रीं सों सप्तशती देव्या मन्त्रसिद्धिम् कुरुष्व मे इदम् तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् कोपितम् रक्ष पार्वती यस्तु कुञ्जिकया देवी हीना सप्तशतीम् पठे न तस्य जायते सिद्धि शरण्ये रोदनम्